मण्डपाय नमः। ॐ लतामण्डपाय नमः। ॐ विद्युन्मण्डपाय नमः। ॐ योगमण्डपाय नमः। ॐ ज्ञानमण्डपाय नमः। ॐ वैराग्यमण्डपाय नमः। ॐ श्रीमण्डपाय नमः। मध्ये आवाहित समस्तदेवताभ्यो नमः। मण्डपपूजा समर्पयामि। ॐ सहस्रशीर्षायामि ध्यानं नारायणाय ध्यायामि ध्यानं समर्पयामि। ॐ सहस्रशीर्षा पुरुषः ॐ नमः शिवाय। ॐ नमो नारायणाय। आवाहित समस्तदेवताभ्यो नमः। आवाहयामि आवाहनं समर्पयामि। ॐ पुरुषः वेदकं सर्वं यद्भूतं गच्छ भव्यम् उदामृतत्वस्येशानः। ॐ नमः शिवाय। ॐ नमो नारायणाय। आवाहित समस्तदेवताभ्यो नमः। रत्नसिंहासनं समर्पयामि। ॐ एतावाज्यं ग्रीष्मगिध्मः शरद्धविः। ॐ नमः शिवाय। ॐ नमो नारायणाय। कपोहिष्ठामगो भुवस्तानवूर्जे दधातन महेरणागचक्षुषे यो पश्युपतमोरसस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामभोगस्य क्षयागजिन्वथ आपो जनयथा जनः। नाश्रुतयः पावकागासु जातः कश्यपोगास्विन्द्रः अग्निन्यागर्भं दधिरे विलोपास्तानः पश्यस्योनाभवन्तो या साकं राजा वरुणो याति मध्ये सत्यामृतेहो पश्यन्तनानां याः पावकास्तानः पश्यस्योनाभवन्तो यासां देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं वयसोऽन्तन्ति शुक्रास्तानः पश्यस्योनाभवन्तो शिवेन मा चक्षुषा पश्यता पश्यवगातनमोपस्पृशतत्त्वचं मे सर्वागुम् अग्निगुम् रक्षतो हुवे भौमगिवर्चोपलमोजो निधत्ता सम्प्रगतीरः वनदता हते तस्मादानद्यो नाम स्थता भो नामानि सिन्धवः यदिन्द्रो वो यतीस्तस्मादापो अनुष्ठन अपकामग्रस्यन्दमाना अवीवरतमोहिकम् इन्द्रावश्यत्रिभिर्देवेस्तस्माद्वारुणाममोहितम् येन देवा अपुनद येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म मुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतकुम्रसम् सपूतमश्न पञ्चामृतदेवताभ्यो नमः। ध्यानावाहनादि षोडशोपचारपूजाः समर्पयामि। ॐ आप्याय सुसमेतते विश्वतः सोमवृष्टियम् भवावाचस्य सङ्गथे पयागुंसि समगन्तवाचाः संवृष्टियान्यभिवादिशाः आप्यायमानो अमृताय सोमदिविष्टवाचस्युत्तमानि दिश्वा आप्यायस्वमजन्तम सोम विश्वाभिरोतिभिः भवानः सप्रथस्तमः साङ्गं सायुधं सवाहनं सपरिवारं सर्वालङ्कारभूषितं सद्यो जातमूर्तिं क्षीरेण स्तपयामि। सद्यो जातं प्रपद्यामि। सद्यो जाताय स्तपयामि। अकारिषञ्जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकर्पणायोगुं शितार्षते आदधिक्राष्टमसा पञ्चकृष्टेशोर्जनिवज्योतिषापस्तदान सहस्रसा शतसा वाज्यर्व पृणत्वमध्वासमिमावचागुंसे साङ्गं सायुधं सवाहनं सपरिवारं सर्वालङ्कारभूषितं वामदेवमूर्तिं श्रद्धास्तपयामि। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। स्नानानन्तरं शुद्धोदकेन स्नापयामि। ज्योतिरसि तेजोऽसि देवो वस्सवितोत्मना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मिक्षरे घृतमस्य ज्योतिर्घृते श्रितो घृतमवस्य धाम अनश्वतमावहमादयस्व स्वाहा कृतं व्रजभवक्षि हव्याम् साङ्गं सायुधं सवाहनं सपरिवारं सर्वालङ्कारभूषितं। तत्पुरुषमूर्तिम् मधुनास्तपयामि अघोरमूर्तिम् आज्येन स्तपयामि अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते हस्तरुद्ररूपेभ्यः। आज्यस्नानानन्तरम् शुद्धोदकेन स्नापयामि। रतागते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवकुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाग्मस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधो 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 साङ्गम् सायुधम् सवाहनम् सपरिवारम् सर्वालङ्कारभूषितम् तत्पुरुषमूर्तिम् मधुना स्तपयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मधुस्नानानन्तरम् शुद्धोदकेन स्नापयामि। तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रकम् हिरण्यम् अद्भ्यः सम्भूतममृतम् प्रजासु तत्सम्भरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरिचिन्तरेगम्। साङ्गम् सायुधम् सवाहनम् सपरिवारम् सर्वालङ्कारभूषितम् ईशानमूर्तिम् शर्करया सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शर्करा स्नानानन्तरम् शुद्धोदकेन स्नापयामि। दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीकुम् सर्वभूतानाम् तामिहोपह्वये श्रियम्। दुर्वारोहन्तु पुष्पिणीः ह्रदाश्च पुण्डरीकाणि समुद्रस्य गृहा इमे। पुष्पम् वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति। काण्डात् प्ररोहन्ति पुरुषः पुरुषः क्षन्ति सूरजः दिवेव चक्षराततम्। अफला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः। नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। मानो महान्तमतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानोवधे पितरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीरिषः। त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्णप्त्रे स्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। इमं मे गङ्गे यमुने सरस्वति श्रुतत्रिस्तोमकं सतता परिष्णया असिक्तया मरुद्वृधे वितस्तयार्चीकेये शृणक्या सुषोमया। गङ्गापि सर्वतीर्थोदकेन स्नापया। यगेवको सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति। इयं वै रजता असौ हरिणी यद्रुक्मौ भवतः आभ्यामेवैनमुभयतः परिगृह्णाति। स्फटिकसङ्काशम् शुद्धविद्याप्रदायकम् शुद्धम् सच्चित्सदानन्दम् शुद्धम् पूर्णमहं भजे। देवहोर्मधुर्यज्ञनेर्बृहस्पतिरुक्थामदानि च गुंसि शक्तिश्वे देवाः सोऽक्तवाचः पृथिवीमातर्मामाहि गुंसेर्मधुमनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतेन देवेभ्यो वाचमुद्यादिकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवाः वन्दो पितरो न मदन्तो। ॐ शान्तिः। नमस्ते सुसन्दने बाहुभ्यामुदते नमः। शिवतमा शिवं बभूवते धनः शिवाय दुर्गाय यादवतया नो रुद्रमृडया राजे रुद्रशिवा तनूरघोरा पापकाशिनी तगानस्तनुमाशन्तमया गिरिशन्ताभिताकशी यामिषं गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरत्प्रदाङ्कुरमाहिपुंसेः पुरुषं जगत् शिवेन वदसा त्वा गिरिशाच्छावदामसि दत्तधनस्तकं सहस्राक्षिशते शुधे विशेषशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनः कवर्दिनो विशल्यो बाणवाङ्मुख अनेशन्द्रस्येष आभुरस्य निशङ्कतिः याते हेतिर्मे षष्ठमहस्ते बभूव।